श्री बटुक भैरव अष्टोत्तर शतनाम स्तोत्रम्। ओम ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खड्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेविता कंकालः कालसमनः कालाकाष्ठतनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खङ्गपाणिः कंकाली धूम्रलोचनः अभेरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभीत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रः त्रिसखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भ शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिः निधीशश्च ज्ञानचक्षुतमोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिशिसखः भूधरो भूधराशीषो भूपतिरभूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भनो मोहनस्तम्भी मारणः क्षोभनस्तथा शुद्धनीलाञ्जनप्राख्यो दैत्यः मुण्डभूषितः बलिभुङ्गनाथो बालो अबालपराक्रमः सर्वापत्तारणो दुर्गे दृष्टभूतनिसेवितः कामी कलानिधि कान्तः कामिनी वस्कृतवशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि। श्रीबटुकभैरवष्टोत्तरशतनाम स्तोत्रम् सम्पूर्णम्।